शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपर सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखी सुस्मेराते मयि जननि दृष्टिः सकरुणा। गते कर्णाभ्यर्णं गरुत इव पक्ष्मानि दधति पुराम्बेतुः चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्टा स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजसत्त्वं बिभ्रत्तमम् इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनये त्रिधुवममुन् त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः पवित्रातुं सङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषास्परिकाः इयं सश्रीर्बद्धच्छदपुटकवाटं कोवलयं जहाति प्रत्यूषे निशिशविघटय्य प्रविशति दृशाद्राग्रीयस्य दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता पनेवा हर्नेवा समकरनिपातो हिमकरः अरालन्ते पालीयुगलम् अगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतु तिरस्सीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धान धिषणां स्फुरत्खण्डाभोग प्रतिफलितताटङ्कयुगलं शतशक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यति अवनिरधमर्केन्दुचरणं महावीरो मारः प्रमदपतये सज्जितपते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगणो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते।